శ్రీ దుర్గా సప్తశతి నాలుగవ అధ్యాయము శ్రీ దుర్గాయ మధ్యమ చరిత్రము ఇంద్రాది దేవతలు దుర్గామాతను స్తుతించుట ధ్యానం ्राभाङ्कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढान् त्रिभुवनमखिलं तेजसा पूरयन्तीन् ध्यायेद्दुर्गाञ्जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामयीः ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तान् तुष्टुबुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्ष जगदात्मशक्त्या निःशेष समूहमूर्त्या महर्षि पूज्याम् भक्त्या नतास्म विदधातु शुभा निशा नः यस्याः प्रभावमतुलम् भगवानन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियाम् हृदयेषु बुद्धिः श्रद्धा सताङ्कुलजनप्रभवस्य लज्जातान्त्वान्नतास्म परिपालय देवि विश्वम् किंवर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चावहेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः दोषैर्न ज्ञायसे सर्वाश्रयाखिलमिदं जगदन् च भूतमव्याकृता हि परम प्रकृतिस्त्वमाद्या समुदीरणेन प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्त सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्घ्यजुषां निधानमुद्गीतरम्यपदपाठवताञ्च साम्नाम् देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परिमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौ प्रसङ्गा श्रीःकैटभारिहृदयैककृताधिवासा गौरीत्वमेव शशिमौलिकृतप्रतिष्ठा हासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्ति कान्तम् अत्यद्भुतं प्रभृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषा दृष्ट्वा तु देवि भ्रुकुटीकरालमुद्यच्च यन्न सद्यः प्राणान्मुमोचमहिषस्तदतीव चित्रम् कैर्जीव्यते हि दर्शनेना देवि परमा भवति भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नितं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव येषां भवति प्रसन्ना धर्म्यानि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं करोति स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदाध्रचित्ता ये बिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपनोऽविपि रिपवोऽपि हि शस्त्रपूता इत्थम् मतिर्भवति तेष्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्ति निवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्डयोग्याननन्तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दयात्वयेत्तम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातन्त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्त अस्माकमुन्मदसुरारि भवन् नमस्ते शूलेन पाहि नो पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि च प्राच्यां रक्षप्रतीच्यां च चण्डिके रक्षदक्षिके ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्धघोराणि तै रक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीरितैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता कुसुमैर्नन्दनोद्भवैः अर्चिता जगतान् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैपैस्तु धूपिता प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतान् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवावूचुः भगवत्या कृतं सर्वं किञ्चिदवशिष्यते यद शत्रुरस्माकं महिषासुरः यद चापि महेश्वरी संस्मृता संस्मृता त्वं नो परमापदः यश्च मत्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने तस्य वितद्धि विभवैर्दनदारादिसम्पदाम् वृद्धये स्मत्प्रसन्ना त्वम् भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाळी बभूवान्तर्हिता नृपा इत्येतत् भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणि सशृणुष्वयाख्यातै यथावत् कथयामि ते ह्रीं ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शक्रादिस्तुतिर्नाम चतुर्दः